ॐ श्री गणेशाय नमः। अथ शनि भार्या एवं शनि स्तोत्रम्। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वर हि स्वयं मंत्रं सर्वकाम फलप्रदां क्रोडं नीलांजन प्रख्यं नीलजीमूत सन्निभां छाया मारतंड संभूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जन नीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वर हि स्वयं मंत्रं सर्वकाम फलप्रदां क्रोडं नीलांजन प्रख्यं नीलजीमूत सन्निभां छाया मारतंड संभूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जन नीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वर हि स्वयं मंत्रं सर्वकाम फलप्रदां क्रोडं नीलांजन प्रख्यं नीलजीमूत सन्निभां छाया मारतंड संभूतं
नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया। कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल। स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां। क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया। कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल। स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां। क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिस्तौति
तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर्कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम् ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर्कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम् ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर्कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः
एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकाम फलप्रदां। क्रोडं नीलाञ्जन प्रख्यं नीलजीमूत सन्निभां छायामार्तण्ड सम्भूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकाम फलप्रदां। क्रोडं नीलाञ्जन प्रख्यं नीलजीमूत सन्निभां छायामार्तण्ड सम्भूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति
सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्।
ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम् ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरः स्वयं मन्त्रं सर्वकामफलप्रदां क्रोडमनीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम् ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्
मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर्कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमाः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुताः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते।